सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। अहमदशाहः जन्मना मुसलमानमतीयः सन् अपि कृष्णस्य महाभक्तः आसीत्। तस्य भक्त्या सन्तुष्टः कृष्णः तदा तदा दर्शनदानेन तम् अनुगृह्णाति स्म। कदाचित् अहमदशाहः उन्नताकारं शिरस्त्रं धृतवान् आसीत्। तदवसरे तस्य पुरतः प्रत्यक्षीभूतः भगवान् कृष्णः सविनोदम् अपृच्छत्, किम् एतत् शिरस्त्रं मह्यं विक्रेतुम् अर्हेत् भवान् इति। श्रीकृष्णस्य वचनं श्रुत्वा अहमदशाहे अपि प्रीत्युद्रेकः जातः। सः अपि विनोदस्वरेण एव अवदत्, अहं विक्रेतुम् इच्छेयं चेदपि तत् क्रेतुं धनं कुत्र अस्ति भवत्सकाशे? धनाभावे शिरस्त्रक्रयणं चिन्तनं न करणीयम् इति। मम समीपे सम्पत्तेः का न्यूनता? कृष्णः अपृच्छत्। महती सम्पत्तिः अस्ति भवत्सकाशे, किन्तु सा तु परलोकसम्बद्धा। तया मम किं प्रयोजनम्? अये, किं मम उपेक्षा क्रियते भवता? न मया उपेक्षा कापि क्रियते, वस्तुस्थितिः उक्ता मया। किं भवान् माम् उपहसति? एवं तर्हि अहमपि भवन्तं जनानाम् उपहासपात्रतां गमयिष्यामि, भवतः विषये अनादरं जनयिष्यामि। भवान् मम भक्तः इत्यतः अस्ति भवती जनानाम् आदरः। अहं लोके वार्तां प्रसारयिष्यामि यत् भवान् मम उपहासं करोति, वास्तविकी भक्तिः भवती नास्ति इति। तदा कोऽपि भवती आदरं न करिष्यति इति अवदत् भगवान्। तदा अहमदशाहः अवदत्, किं मां भाययितुम् इच्छति भवान्? यदि मद्विषयकम् आदरं भवान् न्यूनीकुर्यात् तर्हि अहमपि भवद्विषयकम् आदरं न्यूनीकर्तुं प्रयासं कुर्याम्। भगवान् अल्पेन एव श्रमेण प्राप्यते, सः भक्तानां हृदयेषु एव वसति। हृदये दर्शनात् एव भगवतः दर्शनं प्राप्तुं शक्यं। तस्य अन्वेषणं करणीयं नास्ति, क्वापि गन्तव्यं नास्ति, कठिनं तपः आचरणीयमपि नास्ति इति अहं प्रचारं करिष्यामि। तदा भवतः महत्त्वमपि न्यूनं भवेत् इति। भोः, अहं भवती अनादरं न जनयिष्यामि। भवान् अपि मम महत्त्वं न्यूनीकर्तुं प्रयासं मा करोतु इति उक्त्वा भगवान् अन्तर्हितः जातः। ततः अहमदशाहः कृष्ण कृष्ण राधाकृष्ण इति नामजपम् आरब्धवान्।